अयभव सुहृदः प्रणमामि भवतः सादरम्। इदं तु गोष्पदक्षेत्रम्। अस्मिन् गोष्पदक्षेत्रे भवद्भिः पुरस्तात् परिदृश्यते गायत्री ध्यानमन्दिरम्। एतद् ध्यानमन्दिरं गोष्पदक्षेत्रे गोदावरी प्रवाहात् पुरतः एव भवति। अस्मात् गायत्री ध्यानमन्दिरात् पुरतः एव गोदावरी प्रवाहः भवति। अयं प्रवाहः वस्तुतः गोष्पदक्षेत्रपार्श्वे एव भवति। तथापि प्रावृट्काले यदा आषाढमासः आयाति तदा गोष्पदक्षेत्रे गोदावरी जलं प्रविशति। कदाचित् गोष्पदक्षेत्रे प्रायः देवालयेष्वपि इदं जलम् आयाति। तदा तु देवालये याः मूर्तयः भवन्ति, मूलमूर्तयः, ताः मूर्तयः अपि जले प्रविष्टाः भवन्ति। किन्तु अस्मिन् संवत्सरे तावान् प्रवाहः नागतः। किन्तु गोष्पदक्षेत्रे गोदावरी जलं प्रविशति इति एतत् चित्रं भवद्भिः अत्र द्रष्टुं शक्यते। गोष्पदक्षेत्रे गोदावरी जलं प्रविष्टम् इति स्पष्टतया भवद्भिः अत्र द्रष्टुं शक्यते। एकवारं पश्यन्तु भवन्तः सर्वे। पूर्वकालादपि गौतममहर्षेः विग्रहः अत्रैव परिदृश्यमानः भवति। बहुभ्यः वर्षेभ्यः पूर्वमेव अयं विग्रहः अत्र स्थापितः। सवत्सा गौः एवं गौतममहर्षेः मूर्तिः। अत्र तु गोदावरी नदीदेवतायाः मूर्तिः। एतत् सर्वं गोष्पदक्षेत्रं। वस्तुतः मार्गद्वयम् अत्र भवति गोष्पदक्षेत्रं प्रवेष्टुं। किन्तु मार्गद्वये अपि तत्र रक्षकभटाः तिष्ठन्ति। अन्तः यथा नागच्छन्ति सर्वे तथा ते अवरोद्धुं तत्र तिष्ठन्ति। यतोहि प्रायः जनाः गोदावरीं दृष्ट्वा स्नानार्थम् अन्तः प्रविशन्ति। प्रवाहः अतीव उद्धृततया भवति अत्र। अतः यः कश्चित् किञ्चित् अन्तः गच्छति तर्हि गोदावरी आकृष्य स्वस्मिन् पातयति सर्वान् जनान्। अतः यथा जनाः अत्र अन्तः न प्रविशन्ति तथा ते तत्र संरोधनं कुर्वन्ति। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। शङ्करभगवत्पादानां मूर्तिः इयम्। अत्र मन्दिरमपि भगवत्पादानाम् अत्र अस्ति। अत्र तु अश्वत्थवृक्षाः अस्मिन् क्षेत्रे बहवः भवन्ति। बालात्रिपुरसुन्दरसमेत सुन्दरेश्वरमन्दिरमिदम्। एतत् आञ्जनेयमन्दिरं। गायत्री ध्यानमन्दिरं परिदृश्यते। श्रीकला आर्षविज्ञान ट्रस्ट इति एका संस्था। अस्मत्पितृचरणैः इयं संस्था व्यवस्थापिता। तया संस्थया इदं मन्दिरं निर्माय, गायत्री ध्यानमन्दिरं तया संस्थया निर्माय। पश्यन्तु। कीदृक् सौन्दर्यम् अत्र मन्दिरस्य
गोदावरीजलं शनैः शनैः गोष्पदक्षेत्रम् आयाति। गोष्पदक्षेत्रं परितः कदाचित् गोदावरी जलम् आगत्य सर्वान् देवालयान् एतत् जलं पवित्रीकुर्वदभूत्। इदानीं तावत् जलं नास्ति, किञ्चिदेव उपरि आगतं, किन्तु इतः परं द्वित्रदिनानन्तरम् इतोपि उपरि आगच्छति वा नो चेत् अन्तः गच्छति वा न जानीमः। तथापि इदानीम् एतावत्पर्यन्तं जलमागतमिति अस्माभिः द्रष्टुं शक्यते। अनेकदेवतोपेति भाग्यदे भाग्यदेवते मज्जने पावनं कर्तुं गौतमीत्वमिहागता। पापापहरणं मे स्यात् पुण्योपहरणं तथा, तदर्थं त्वयि गाहेहं गोदावरी आसुपालय। उद्घाटयामि मम हृन्नितरां त्वदीय वागात्मवारिलहरी परिशुद्धतायै। गोदावरी प्रहितकान्तिरसि स्वयं मे त्वत्सन्नुतौ वरवचस्करताञ्च देहि। मम तु भक्तिः गोदावर्यां वर्तते। सर्वासु नदीषु उत्तमा नदी गंगा, तथापि गोदावर्याः नामान्तरमस्ति वृद्धगंगा इति। अर्थात् शिवजटाजूटात् साक्षात् आगता इयं नदी। अत्र विशेषः, इयं नदी अखण्डा अत्र प्रवहति। इतः परं धविळेश्वरम् इति ग्रामः नगरं वर्तते। ततः तत्र भागद्वयेन गोदावर्याः प्रवाहः भवति। ततः सप्तसु भागेषु सप्तधा विभक्ता गोदावरी। एवं गोदावरी जनपदेषु सर्वत्र प्रवहति इयं गोदावरी। अन्ते अन्तर्वेदिक्षेत्रे समुद्रे प्रविशति। कथमस्ति इयं गोदावरी, कथमस्ति इदं क्षेत्रम्, एतत् सर्वं भवन्तः कामेण्ट् रूपेण अर्थात् व्याख्यारूपेण व्याख्यानपेटिकायाम् अर्थात् कामेण्ट् बाक्स् मध्ये कामेण्ट् कुर्वन्तु, अर्थात् व्याख्यानं कुर्वन्तु। एवमेव यदि भवद्भ्यः इदं रोचते तर्हि इच्छासङ्केतमपि ददतु। इच्छासङ्केतं नाम लैक् इति। एवं सर्वे यथा पश्यन्ति तथा सर्वेषां कृते एतत् वीडियो यदस्ति तत् सर्वेषां कृते प्रसारयन्तु, अर्थात् शेर् कुर्वन्तु। बहु सुंदरं क्षेत्रमिदं। विजयवाटिकातः ये राजमहेन्द्रवरं गच्छन्ति, अर्थात् राजमहेन्द्रवरं प्रविश्य राजमहेन्द्रवरात् विशाखपट्टणं वा गच्छन्ति, तदा तन्मध्ये अत्र गोवूरु नगरं स्पृष्ट्वैव सर्वे राजमहेन्द्रवरं गच्छन्ति। एवं यदा आगच्छन्ति भवन्तः गोष्पदक्षेत्रमपि आगच्छन्तु। अत्र गोदावर्यां स्नानं कुर्वन्तु। स्वच्छतरा गोदावरी। अत्र तु जले यत्किञ्चिदपि कालुष्यं न भवति। अर्थात् इदानीं बह्वीषु नदीषु कर्मागारेभ्यः आगतं यत् कालुष्यं भवति तत्सर्वमपि नदीजले एव प्रविशति। सम्प्रति बहुत्र एवमेव नदीषु अवस्थितिः अस्ति।
किन्तु अत्र तथा नास्ति। अत्र कर्मागारस्य जलं नद्यां प्रवेष्टुं न शक्यते, यतोहि एतत् कर्मागारेभ्यः दूरतया गोष्पदक्षेत्रं भवति, सम्यक् प्रवहति अत्र। यदा गोदावरीपुष्करः आयाति तदा बहवः जनाः गोष्पदक्षेत्रमेव आगत्य अत्र स्नानं कुर्वन्ति, एवम् अत्र पितृकर्म अपि आचरन्ति। भवतु नमः सर्वेभ्यः। यदि रोचते भवद्भ्यः एतत् दृष्ट्वा इच्छासङ्केतं ददतु, एवं सर्वेषां कृते एतद् वीडियो यदस्ति तत् प्रसारयन्तु। भवदीयः श्रीनिवासशर्मा। नमो वः।